ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ती चणैर्गुण्यैर्महर्षिभिर्हरतिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासस्वरप्रकरणं पठन्तः स्मः। समासस्वरप्रकरणस्यास्य अस्माकं क्रमे 20 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र विगतपाठे आरब्धस्य उभे वनस्पत्यादिषु युगपत् इत्येतस्य सूत्रस्य उदाहरणान्तराणि अपि दृष्टानि। बृहस्पतिं यः बृहच्छब्दोऽत्राद्युदात्तो निपात्यते हर्षया शचीपतिम् इति उदाहरणान्तरं दृष्टं। शार्ङ्गरवादित्वात् आद्युदात्तः शचीशब्दः शचीभिर्न इति दर्शनात् तनूनपादुच्यते। तनूनपात् इति अत्र उदाहरणं साधितं। ततः नराशंसं वाजिनम् इति वाक्ये नराशंसम् इति उदाहरणं साधितं। तत्र निपातनात् दीर्घः भवति रेफोत्तरवर्तिनः अकारस्य इत्युक्तं। शुनश्शेपम् इति च अत्र अन्तिमम् उदाहरणं दृष्टं। ततः सूत्रं पठितं देवताद्वन्द्वे च इति। तत्र देवतावाचकानां द्वन्द्वे उभे युगपत्प्रकृत्या स्तः इति उक्तम्। आय इन्द्रावरुणौ इन्द्रा बृहस्पती वयं देवता किं प्लक्षण्यग्रोधौ। ततः द्वन्द्वे किम् अग्निष्टोमः इति प्रत्युदाहरणद्वयमपि दृष्टम्। उभे युगपत्प्रकृतिस्वरः तु इन्द्रा बृहस्पती इति उदाहरणे दृष्टम्। ततः नोत्तरपदेऽनुदात्तादावपृथिवीरुद्रपूषमन्थिषु इति अग्रिमं सूत्रं पठितं। पृथिव्यादिवर्जिते अनुदात्तादौ उत्तरपदे प्रागुक्तं न इति सूत्रस्य अर्थः दृष्टः। इन्द्राग्निभ्यां कं वृषणः अपृथिवीत्यादौ किम् उदाहरणमुक्ता। ततः प्रत्युदाहरणानि उक्तानि। द्यावा पृथिवी जनयन् आद्युदात्तो द्यावा निपात्यते पृथिवीत्यन्तोदात्तः सोमा रुद्रौ रोदेर्णिलुक्च इति रगन्तो रुद्रशब्दः इन्द्रापूषणौ श्वन्नुक्षन् पूषन् इति पूषा अन्तोदात्तो निपात्यते शुक्रामन्थिनौ मन्थिन्निन्नन्तत्वात् अन्तोदात्तः उत्तरपदग्रहणम् अनुदात्तादौ इत्युत्तरपदविशेषणं यथा स्यात् द्वन्द्वविशेषणं मा भूत्। अनुदात्तादाविधि विधिप्रतिषेधयोः विषयविभागार्थम् इत्युक्तम्। ततः अन्तः इति अधिकारः आरब्धः। अधिकारोऽयं। ततः थाथ घञ् ताज् वित्रकाणाम् इति सूत्रं पठितं। था अथ घञ् ता अच् अप् इत्र का एतदन्तानां गतिकारकोपपदात् परेषाम् अन्तः उदात्तः इति सूत्रस्य अर्थः दृष्टः। प्रवृद्धस्यायोः आवसथः इति तत्र थ अपि च अथ प्रत्यये परतः उदाहरणद्वयं दृष्टं।
ततः घयः उदाहरणं प्रभेदः, घयन्तस्य उदाहरणं प्रभेदः, क्तान्तस्य धर्ता वज्री पुरुष्टुतः, पुरुष्टुतः इति पुरुषु बहुप्रदेशेषु स्तुतः इति विग्रहः। अच् न अचः उदाहरणं प्रक्षयः, अपः उदाहरणं प्रलवः, इत्रस्य उदाहरणं प्रलवित्रं, कप्रत्ययस्य उदाहरणं गोवृषः। अत्र मूलविभुजादित्वात् कः भवति इत्युक्तं गतिकारकोपपदादित्येव भवति। सुस्तुतं भवता इत्यत्र सु इत्येतस्य गतित्वं नास्ति, कारकत्वं नास्ति, उपपदत्वम् अपि नास्ति। गतित्वस्य च बाधाः प्रकृते कर्मप्रवचनीयसंज्ञया जायते। कर्मप्रवचनीयत्वे सति तत्र नाम गत्यादिषु अन्तर्भावाभावात् प्रकृतसूत्रेण उक्तम् अन्तोदात्तमपि न भवति इति। ततः सूत्रं पठितं सूपमानात् क्तः सोरुपमानाच्च परं क्तान्तम् अन्तोदात्तं ऋतस्य योनौ सुकृतस्य इति इत्यत्र विचारः कृतः। सु एतस्मात् परतः अन्तोदात्तत्वस्य क्तान्तस्य इदमुदाहरणं दृष्टम्। उपमानवाचकात् तु शशप्लुतः इति उदाहरणं दृष्टम्। अत्रापि अन्तोदात्तता दृष्टा। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। प्रलव इति ऋतोरप्, प्रलवित्रमिति अर्तिलूधू सुखनसहचर इत्रः, गोवृष इति गां वर्षति इति विग्रहः, वृषुसेचने वृषादीनाञ्च इत्याद्युदात्तोऽयं सुस्तुतमिति सुपूजायामिति कर्मप्रवचनीयः। अव्ययपूर्वपदप्रकृतिस्वर एव। सूप सुकृतस्येति गतिरनन्तरः इति प्राप्ते शशप्लुतमिति शश इव प्लुतमिति विग्रहः तृतीया कर्मणि इति प्राप्तम् इति तत्र एतावत्पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे अस्य समासस्वरप्रकरणस्य 20तमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे समासस्वरप्रकरणस्य तत्र 21तमः पाठः आरब्धः भवति। समीचीनं। तत्र अधुना अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। व्याख्याता तु अग्रिमस्य सूत्रस्य उदाहरणचर्चां कुर्वन्नस्ति, परन्तु वयं तावत् मूले अग्रिमं सूत्रं पश्यामः। अग्रे तत्र सूत्रं भवति संज्ञायामनाचितादीनाम् इति। तत्र संज्ञायाम् इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। अनाचितादीनाम् इति षष्ठी विभक्तेः बहुवचनान्तं पदं भवति। सम्यक्। तत्र आचितः आदिः येषान्ते आचितादयः, एवं बहुव्रीहिः भवति। न आचितादयः अनाचितादयः तेषाम् अनाचितादीनाम्, एवं च बहुव्रीहिगर्भनञ्तत्पुरुषसमासः प्रकृते भवति। एवं खलु। सूपमानात् क्तः इत्यतः क्तः इत्यनुवर्तते। गतिकारकोपपदात् कृत् इत्यतः गतिकारकोपपदात् इत्यनुवर्तते। अपि च उत्तरपदादिः इत्यतः विभक्तिविपरिणामेन उत्तरपदम् इति आयाति। अन्तः इति अधिकारः अस्ति एव। आदिरुदात्तः इत्यतः आदिः इति च अत्र लभ्यते। समीचीनं।
तर्हि कः सूत्रार्थः? सूत्रार्थः मूले उक्तः वर्तते, तं पश्यामः। गतिकारकोपपदात् क्तान्तम् अन्तोदात्तम् आचितादीन् वर्जयित्वा इति। तत्र अयं गणपाठः अस्माभिः द्रष्टव्यः। नाम के एते आचितादयः इति चेत् आचित, पर्याचित्, आस्थापित, परिगृहीत, निरुक्त, निरुक्त इत्यपि अस्ति तत्र शब्दः, प्रतिपन्न, अपश्लिष्ट, प्रश्लिष्ट, उपहित, उपस्थित, संहितागवि इति तत्र एते शब्दाः अस्मिन् गणे पठिताः वर्तन्ते। अतः एतान् शब्दान् मनसि कृत्य अग्रिमम् अत्र वयम् उदाहरणे चिन्तनं कुर्मः। सूत्रार्थः ज्ञायते एव, गतिकारकोपपदात् क्तान्तम् अन्तोदात्तं भवति, परन्तु ते क्तान्ताः अथ तत् क्तान्तं यत् पदं तद् आचितादिषु नान्तर्भवेत् इति। उपहूतः शाकल्यः इत्यस्ति। व्याख्याता कथयति, ह्वेयोनिष्ठायां यजादित्वात् सम्प्रसारणं वचसुपि यजादिनाङ्किति इत्यनेन सम्प्रसारणं भवति। हूतशब्दस्य रूपसिद्धेः विषये उच्यमानं वर्तते। सम्यक्। अत्र गतिसंज्ञकः उप इति वर्तते, ततः हूत इति क्तान्ततां भजते। अतः प्रकृते अपि च अयं हूत इति शब्दः आचितादिगणे अपि नास्ति इति कृत्वा प्रकृते संज्ञायामनाचितादीनाम् इत्यनेन उत्तरपदस्य अन्त्यस्य अचः नाम त इत्यत्र विद्यमानस्य अकारस्य उदात्तता भवति। ततः तत्र अनुदात्तं पदमेकवर्गम् इत्यनेन शेषनिघातः भवति। अन्ये स्वराः अत्र अनुदात्ताः सम्पद्यन्ते इति। परिजग्धः कौण्डिन्यः इति अग्रिमम् उदाहरणं वर्तते। अदो जग्धादेशः, अदो जग्भिर्लिप्तिकिति जग्दादेशः पठितः अस्ति खलु अस्माभिः। क्तान्तः अयं प्रयोगः कः? परिजग्धः अदधातोः क्तप्रत्यये परतः एषा व्यवस्था भवति। अत्रापि संज्ञायामनाचितादीनाम् इत्यनेन सूत्रेण उत्तरपदान्तोदात्तता भवति। तस्मात् शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यनेन अन्ये अत्र अनुदात्ताः सम्पद्यन्ते। व्याख्याता कथयति, उभयत्र गतिरनन्तरः इति प्राप्तम्। एवं खलु। इदञ्च सूत्रम् अस्माभिः पूर्वं पठितं। तत्र उच्यते खलु, कर्मार्थे क्तान्ते परे अव्यवहितः गतिः प्रकृत्या इति। अतः तत्र तस्य नाम अव्यवहितस्य गतेः प्रकृतिभावः अत्रापि प्राप्तः इति कृत्वा तथा न भवति। उत्तरपदान्तोदात्ततैव प्रकृते भवति इति भावः। ततः प्रत्युदाहरणं व्याख्याता इङ्गितं करोति प्रत्युदाहरणं प्रति। अनेति किमिति, अनाचितादीनामिति किमर्थमित्यर्थः। आचितं सम्यक् कथयति व्याख्याता, आचितमित्यादि चियचयने। ततः आस्थापितम् इत्यत्रापि कथयति, ष्ठा गतिनिवृत्तौ निजन्तः कः? आस्थापितम् इत्यत्र निजन्तः वर्तते। आभ्यां कर्तरिक्तप्रत्ययः आभ्यां वर्तते इति। परन्तु अत्र नाम आचितादिगणे पाठसामर्थ्यात् प्रकृते उभयत्र आङ् इति गतिसंज्ञकात् परतः उत्तरपदस्य क्तान्तभूतस्य तत्र उत्तरपदान्तोदात्तता न भवति इति अत्र विशेषः। एवं खलु। इति अस्मिन् सूत्रे आहत्य विशेषो भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रे सूत्रं भवति प्रवृद्धादीनाञ्च इति।
तत्र प्रवृद्धादीनाम् इति षष्ठीविभक्तेः तत्र बहुवचनान्तं पदं भवति। सम्यक्। तत्र च इति तु अव्ययपदं भवति। प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। ततः पूर्वं विग्रहः द्रष्टव्यः। प्रवृद्धः आदिः येषान्ते प्रवृद्धादयः, तेषां प्रवृद्धादीनां सूपमानात् क्तः इत्यतः क्तः इत्यनुवर्तते। गतिकारकोपपदात् कृत् इत्यतः कृत् इति च अनुवर्तते। ततः उत्तरपदादिः इत्यतः उत्तरपदमित्यनुवर्तते। अन्तः इति अधिकारः अत्र अस्ति एव। ततश्च आदिरुदात्तः इत्यतः उदात्तः इति च अनुवर्तते। कः सूत्रार्थः मूले द्रष्टव्यं। येषां क्तान्तम् उत्तरपदम् अन्तोदात्तं। प्रकृते नाम अत्र गणे पठितानां शब्दानाम् उत्तरपदं यदि क्तान्तं वर्तते सम्यक्, तर्हि तेषामपि तस्यापि अन्तोदात्तता भवति। ततः उदाहरणानां दर्शनात् पूर्वम् अत्र गणे के शब्दाः सन्ति इति एकवारं गणपाठं पठामः। प्रवृद्धं यानं, प्रवृद्धो वृषलः, प्रयुता सष्णवः, आकर्षे आवहितः, आवहितो भागेषु, खट्वारूढः कविशस्तः इत्यादयः शब्दाः प्रकृते वर्तन्ते। सम्यक्। प्रवृद्धः प्रयुतः, प्रयुक्तः इत्येव खलु। प्रयुतः व्याख्याता तु कथयति प्रयुक्त इति। प्रवृद्धः प्रयुक्तः इति कथयति। प्रवृद्धशब्दस्य अर्थः उच्यमानः अस्ति इति चिन्तयामि। नैव, सत्यं सत्यं। मूले तु प्रयुतः इति अस्ति खलु। प्रयुतशब्दः अस्माभिः गणे दृष्टः खलु। प्रयुताः सष्णवः इत्यत्र व्याख्याता प्रयुक्ता इति कथयन् अस्ति। वस्तुतः प्रयुत इत्येव स्यात्। मानवः युज्यधातुः चेत् क्ता इति न प्रयुक्ता इति भवेत्। तद् व्याख्याता अग्रे स्वयमपि कथयन् अस्ति खलु। वृद्धौ नाम प्रवृद्ध इत्यत्र प्रपूर्वकात् वृद्धधातोः क्तप्रत्ययान्तः प्रवृद्ध इति शब्दः। प्रयुत इत्यत्र प्रपूर्वकात् युमिश्रणामिश्रणयोः तदेव कथयति खलु, युमिश्रणे। अतः प्रयुत इत्येव तत्र अवगन्तव्यं। तर्हि प्रकृते अपि तदेव नाम क्तान्तस्य उत्तरपदस्य अत्र निघात एतद् नाम प्रकृतिस्वरः नाम उत्तरपदान्तोदात्तता भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति। समीचीनम्। अग्रे कथयति व्याख्याता असंज्ञार्थोऽयमारम्भः इति मूले उक्तं खलु। असंज्ञार्थः अयम् आरम्भः। सत्यं, मूलपङ्क्तिः एषा। कथयति संज्ञायां तु संज्ञायामनाचितादीनाम् इत्येव सिद्धम् इति भावः। आकृतिगणोऽयं नाम अयम् आकृतिगणः वर्तते। एवं जातीयाः अन्येपि शब्दाः अत्र अन्तर्भावयितुं शक्याः इति अभिप्रायः। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति। अग्रे सूत्रं प्रति इङ्गितं क्रियते। कारकाद्दत्त, मूलं पश्यामश्चेत् कारकाद्दत्तश्रुतयोरेवाशिषि इति भवति सूत्रं। सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। तत्र कारकात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। ततश्च दत्तश्रुतयोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति।
एव इति अव्ययं भवति। आशिषि इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। समीचीनं। तत्र संज्ञायामनाचितादीनाम् इत्यतः संज्ञायाम् इत्यनुवर्तते। सूपमानात् क्तः इत्यतः क्तः इत्यनुवर्तते। अन्तः इति अधिकारः अस्ति एव। उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते। उदात्तः आदिरुदात्तः इत्यस्मात् उदात्तः इति च अनुवर्तते। शेषपूर्णेन सूत्रार्थः उक्तः वर्तते मूले। किं? संज्ञायाम् अन्त उदात्तः। व्याख्याता सूत्रार्थं कुर्वन्नस्ति, पश्यन्तु। तत्पुरुषे संज्ञायाम् आशिषि उक्तं खलु, कारकात् दत्तश्रुतयोरेव आशिषि। अपि च अत्र मया विग्रहः न उक्तः खलु, दत्तश्च श्रुतश्च, दत्तश्रुतौ दत्तश्रुतयोः कारकात् दत्तश्रुतयोः एव आशिषि। अधुना सूत्रार्थं पश्यामः। तत्पुरुषे संज्ञायां कारकात् परयोः दत्तश्रुतयोरेव, नाम दत्तशब्दः श्रुतशब्दश्च, दत्तश्रुतयोरेव क्तान्तयोः अन्तः उदात्तः स्यात्। ततः वरतव्यौ क्तान्तौ स्तः, एवं खलु, तयोरेव तत्र उदात्तः भवति इति उच्यते। सम्यक्। अग्रे कथयति, संज्ञायामनाचितादीनाम् इत्यनेन विहितम् अन्तोदात्तत्वम् अनेन नियम्यते। अत्र नियमनं क्रियते। सम्यक्। परन्तु किमुक्तं, तत्पुरुषे संज्ञायाम् आशिषि, एवं खलु, आशिषि अत्र विशेषेण नियमः क्रियमाणः वर्तते। देवदत्तः, विष्णुश्रुतः, अत्र संज्ञा गम्यमाना वर्तते, एवं खलु। अपि च किमुक्तं, तत्पुरुषे संज्ञायाम् आशिषि, आशीर्वादविवक्षा प्रकृते वर्तते। किञ्च संज्ञायां नैव, आशिषि कारकात् परयोः, कारकत्वं प्रकृते पूर्वपदस्य देव इत्येतस्य अपि च विष्णु इत्येतस्य भवति। एवं खलु। क्तान्तयोः अन्तः उदात्तः भवति, अतः अन्तोदात्तता प्रकृते भवति। तदेव व्याख्याता उदाहरणस्य विग्रहादिकमपि पश्यन्नस्ति। पश्यन्तु, नाम कथमत्र आशीर्वादार्थोऽपि भवति इत्यपि कथयन्नस्ति। कथयति, देवदत्त इत्यादि देवाः एनं देयासुः इत्येवं प्रार्थितैः देवदत्तो देवदत्तः इत्येवं प्रार्थितैः देवैः दत्तः देवदत्तः आशिषिलिङ्ग्लोटौ इति वर्तमाने क्तिचिक्तौ च संज्ञायाम् इति क्तः। एवं खलु, देवपूर्वकात् दत्त इत्यत्र क्तप्रत्ययः एतेन भवति। दोददघोः इति ददादेशः। सम्यक्। विष्णुदत्त विष्णुश्रुत इत्यत्रापि कथयति, विष्णुः एनं श्रूयात् इत्येवं प्रार्थिते, विष्णुना श्रुतः विष्णुश्रुतः, तत्प्रत्ययः पूर्ववत् इति। अतः प्रकृते समासान्तोदात्तता भवति, नाम उत्तरपदान्तोदात्तता, समासान्तोदात्तता इति न, उत्तरपदान्तोदात्तता भवति। तस्मात् अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः यथा यथं प्रकृते अवगन्तव्यः। सम्यक्। ततः कथयति, कारकात् किं सम्भूतो रामायणः इति। प्रकृते कारकात् परतः भूधातोः क्तान्तः न विहितः वर्तते, एवं खलु, इति एकम्। अपि च तद् व्याख्याता कथयति, कारकादित्यनुच्यमाने गतिकारकोपदादिति तृतीयाधिकाराद्यथा कारकान्नियमो भवति तथैव गतेरपि स्यात्, एवं खलु। एतत् प्रत्युदाहरणं वस्तुतः संज्ञायामनाचितादीनाम् इत्यत्र सम्बध्यते वा इति द्रष्टव्यम्। यतः प्रकृतसूत्रे तु कारकात् दत्तश्रुतयोरेव आशिषि, तत्र तु दत्तशब्दः श्रुतशब्दश्च परतः अपेक्षितः एव सम्भूत इत्यत्र च सः शब्दः नास्ति।
एवं खलु। अपि च प्रकृते सम् इति कारकत्वं न भजते, तस्मात् परतः तत्र क्तान्तं यद्वर्तते तत् नास्ति। नाम कारकात् परतः नास्ति, सम् इत्येतस्मात् तु परतः अस्ति एव इति भावः। अतः तत्र परन्तु कारकात् वस्तुतः पश्यामः चेत् अत्र विशेषेण उक्तं वर्तते, अतः इदं प्रत्युदाहरणं सम्भवत्यपि वा इति द्रष्टव्यम्। एवं खलु। यतः परतः दत्तशब्दः वा अथवा श्रुतशब्दः नास्ति खलु, तर्हि अस्य सूत्रस्य प्रत्युदाहरणत्वम् अस्य कथं युज्येत इति चिन्तनीयं। किमुक्तवान् व्याख्याता, कारकादित्यनुच्यमाने गतिकारकोपपदात् इति तृतयाधिकाराद्यथा। अत्र तृतीयं नाम तृतीयाधिकारः नाम कः, नाम तत्र अस्ति खलु गतिकारकोपपदात् कृत्, तत्र तृतीयं वर्तते। तत् किं, प्रथमः कः गतिः, द्वितीयः कः कारकं, चतुर्थः कः उपपदं, क्षन्तव्यं, तृतीयः कः उपपदम् इति। तदेव कथ्यते कारकादिति अनुच्यमाने, नाम अत्र कारकादिति यदि नोच्येत, गतिकारकोपपदात् इति तृतीयाधिकारात् यथा कारकनियमो तृतीयाधिकारात् यथा कारकान् नियमः भवति तथैव गतेरपि स्यात् इति कथयति। यदि कारकात् इति नोच्येत, एवं खलु, तर्हि कारकादिति यदि नोच्येत तर्हि सत्यं गतिकारकोपपदात् इति नियमः अत्रापि गतिसंज्ञकस्यापि स्यात्। परन्तु तथापि परतः दत्तशब्दः वा श्रुतशब्दः नास्ति खलु, अतः प्रत्युदाहरणं तादृशम् अत्र ग्राह्यं यत्र दत्तशब्दः अथवा श्रुतशब्दः अपि परतः भवेत् इति चिन्तयामि। इतोपि सुधीभिः अत्र ग्रन्थाभिप्रायः यथामति यथा सामर्थ्यं गृहीतुं शक्यः। ततः एव किमिति, ततः पूर्वं किमुक्तवान्, मूले दत्तश्रुतयोः किं देवपालितः। अत्र सर्वाणि निमित्तानि सन्ति, परन्तु श्रुतशब्दः दत्तशब्दो वा परतः नास्ति इति कृत्वा प्रकृते तत्र समासान्तोदात्तता न भवति इति भावः। क्षन्तव्यः, उत्तरपदान्तोदात्तता न भवति इति। अतः अत्र नाम स्वरान्तरमेव द्रष्टव्यम्। उत्तरपदान्तोदात्तता तु न भवति प्रकृतसूत्रेण। एव किमिति इति मूले उक्तं खलु, तत्तु अग्रे कथयन्नस्ति। ततः पूर्वं काश्चन पङ्क्तयः वर्तन्ते मूले, ताः पठामः। कथयति, अस्मान् नियमादत्र संज्ञायामनाचितादीनाम् इति न। सम्यक्, तृतीया कर्मणि इति तु भवति। नाम अस्मान् नियमात् नाम तत्र दत्तश्रुतयोः ग्रहणात् अथवा कारकात् दत्तश्रुतयोरेवाशिषि इति यच्च पठ्यमानम् अस्ति तद्नियमकारणात् किमुच्यते, नाम देवपालित इत्यादिषु संज्ञायामनाचितादीनाम् इत्यनेन अन्तोदात्तता न भवति, अपि तु तृतीया कर्मणि इत्यनेन सूत्रेण पूर्वपदभूतं यत् तृतीयान्तं तस्य प्रकृतिस्वरः तु भवति इति अभिप्रायः अत्र अवगन्तव्यः। ततः एव किं, व्याख्याता इङ्गितं करोति खलु, एव किमिति तत्र मूले कथयति, किं, कारकावधारणं यथा स्यात् दत्तश्रुतावधारणं मा भूत्, अकारकादपि दत्तश्रुतयोः अन्तः उदात्तः भवति संश्रुतः इति कथयति। व्याख्याता कथमग्रे वर्धते पश्यन्तु। एव किमिति, सिद्धेधिकारे आरभ्यमाणः अन्तरेण अपि एवकारं नियमार्थः भविष्यति इति प्रश्नः। एवं खलु, नियमार्थः खलु भविष्यति, अतः किमपि तत्र प्रयोजनमस्ति वा एवकारस्य इति चेत् अस्ति। किमुच्यते, कारकावधारणमित्यादि इत्यस्ति।
यद्मूले उक्तं तस्य अर्थः अवगन्तव्यः। एवं खलु व्याख्यातुः तत्र नाम अभिप्रायः अवगतः खलु। नाम सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति इति कृत्वा अस्मान् नियमादत्र संज्ञायामनाचितादिनां न इत्यस्य नियमस्य प्रवृत्तिः भविष्यति खलु। तृतीया कर्मणि इति तु भवति इति इत्यादि नियमः यः उक्तः सः भविष्यति खलु। एव ग्रहणं कुतः खलु। तद् कारकावधारणं यथा स्यात्, नाम कारकात् परतः अपेक्षितः शब्दः इति अवधारणं यथा स्यात्, दत्तश्रुतावधारणं मा भूत्। परन्तु दत्तशब्दः अथवा श्रुतशब्दः एव परतः अपेक्षितः इति अवधारणं मा भूत्। अकारादपि दत्तश्रुतयोः अन्तः उदात्तः भवति। एवं खलु। अकारात् इति न, अकारकात्। मया एव दुष्टं पठितम्। अकारकादपि दत्तश्रुतयोः अन्तः उदात्तः भवति, संश्रुतः। परन्तु किमुक्तं, नाम कारकावधारणं यथा स्यात् दत्तश्रुतावधारणं मा भूत् इति। अत्र व्याख्याता कथयति पश्यन्तु। असति ह्येवकारे विपरीतनियमोऽपि स्यात्, कारकादेव दत्तश्रुतयोः इति। एवञ्च कारकात् दत्तश्रुतयोर्न स्यात्, अकारकात् दत्तश्रुतयोर्न स्यात् इष्यते च। अत एव तत् प्रत्युदाहरणं पूर्वं दर्शितं खलु। कारकात् किं सम्भूतो रामायणः। सम्यक्। अधुना तस्यापि रहस्यविमोचनं जायमानमस्ति। अस्तु, कथयति तथा कारकस्य अनियतत्वात् देवपालितः इत्यादौ अन्तोदात्तः स्यात्। अतः कारकावधारणं यथा स्यात् तत् श्रुतावधारणं मा भूत् स्यात्, दत्तश्रुतावधारणं मा भूत् इत्येवमर्थम् एवकारग्रहणमित्यर्थः। सम्यक्। एवकारस्य एतदर्थं प्रयोजनम् अस्ति। संश्रुतः इति अस्ति खलु। तत्र श्रुतशब्दः तु परतः अस्ति, परन्तु कारकात् परतः सः नास्ति। अतः कारकभिन्नादपि परतः तदेव किम् उक्तं खलु, अकारकादपि दत्तश्रुतयोः अन्तोदात्तः भवति इति। अयञ्च अर्थः तदेव। कारकावधारणं यथा स्यात् दत्तश्रुतावधारणं मा भूत् इत्यस्य च अर्थः तदेव स्वीकृतं वर्तते। नाम दत्तशब्दः श्रुतशब्दो वा प्रकृते नास्ति चेदपि चिन्ता नास्ति, अस्ति चेदपि तत् कारकात् परतः एव अपेक्षितः दत्तशब्दो वा श्रुतशब्दो वा इत्यपि नास्ति इति एव कारेण अत्र गृह्यते इति भावः। एवं खलु। ततः किं कथयति, आशिषि किं देवैः खाता देवखाता। एवं खलु। तृतीया कर्मणि इति पूर्वपदप्रकृतिस्वरः भवति। क्व देवखाता इत्यत्र यतः प्रकृते आशीर्वादार्थः नास्ति इति कृत्वा। सम्यक्। अग्रे च किं कथयति, आशिष्येव इत्येवम् अत्रिष्टः नियमः। आशिषि ग्रहणं कृतमस्ति खलु। नाम आशिषि एव इति एवम् अत्र इष्टः नियमः। तेन अनाहतः नदति देवदत्तः इत्यत्र न शङ्खविशेषस्य संज्ञा एषा। का देवदत्तः इति। अनाहतः नदति देवदत्तः इति कश्चन प्रयोगः तत्र देवदत्त इति शब्दः प्रयुक्तः वर्तते इति कृत्वा तत्र आशीर्वादः प्रकृते गम्यमानः नास्ति इति कृत्वा अन्याः सर्वाः योग्यताः अन्यानि सर्वाणि निमित्तानि सन्ति चेदपि प्रकृते उत्तरपदान्तोदात्तता न भवति। अपि तु तृतीयाकर्मणि इत्यनेन पूर्वपदप्रवृत्तिस्वरता एव भवति। सम्यक्। आशिषि इत्येवम् अत्रेष्टो नियमः, नाम इत्येवम् अपि अत्र नियमः इष्टः वर्तते। अयमेव नियमः इष्टः इति नास्ति। एवं खलु इति अस्ति अत्र विशेषः। समीचीनं। तदेव उक्तं खलु मूले, तृतीया कर्मणि इति पूर्वपदप्रकृतिस्वरत्वमेव भवति इत्युक्तम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठनीयं वर्तते।
अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति, कथयति इत्थं। मूले सूत्रं पश्यामश्चेत् इत्थं भूतेन कृतमिति च इति अस्ति सूत्रं। तत्र इत्थं भूतेन इति तृतीयाविभक्तेः एकवचनान्तं पदं भवति। कृतम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। इति अव्ययं भवति, च इति चापि अव्ययं भवति। सम्यक्। प्रकृते इत्थं भूत् इत्येतस्य कथं विग्रहः इति चेत् इत्थं प्रकारम् आपन्नः इति इत्थं भूतः तेन। व्याख्याता कथयति खलु, इत्थं प्रकारम् आपन्नः इत्थं भूतः तेन कृतम् इत्यर्थे। अस्तु। ततः प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यम्। इति चेत् कारकात् दत्तश्रुतयोरेव शिशि इत्यतः कारकात् इति लभ्यते। सूपमानात् क्तः इत्यतः क्तः इति आयाति। अन्तः इति अधिकारः अस्त्येव। उत्तरपदादिः इत्यतः विभक्तिविपरिणामेन उत्तरपदस्य इति लभ्यते। उदात्तः इति तत्र आदिरुदात्तः इत्यतः लभ्यते। उत्तरपदादिः इत्यत्र उत्तर इति षष्ठ्याः लुक् इति उक्तं खलु, तथा चेत् विभक्तिविपरिणामस्य अपेक्षा नास्ति, उत्तरपदस्य इति आयात्येव। समीचीनं। तत्र मूले सूत्रार्थः कृतः दृश्यते। पश्यामः किं कथयति। इत्थं भूतेन कृतम् इत्येतस्मिन्नर्थे, इत्थं भूतेन कृतम् इत्येतस्मिन्नर्थे यः समासः तत्र कृतान्तम् उत्तरपदमन्तोदात्तं स्यात्। सम्यक्। इति सूत्रस्य अर्थः। उदाहरणं द्रष्टव्यं। व्याख्याता उदाहरणं प्रति इङ्गितं करोति। सुप्तप्रलपितमित्यादि। सुप्तप्रलपितं। प्रथमम् उदाहरणं पश्यामः। सुप्तप्रलपितम् इति। सुप्तेन प्रलपितम् एवं खलु, तत्र उक्तं खलु। नाम तत्र इत्थं प्रकारम् आपन्नः, तर्हि प्रकृते सुप्तावस्थाम् आपन्नः यः वर्तते तेन प्रलपितम्। अतः सुप्तप्रलपित इत्यनयोः प्रकृते समासः भवति। अपि च तत्र किमुक्तं, नाम इत्थं भूतेन कृतमिति इति उक्तं खलु। अत्र पूर्वपदेन तृतीया विभक्तिः भवति, सुप्तेन प्रलपितम्। अतः उत्तरपदं यद् वर्तते तत् क्तान्तमपि अत्र वर्तते। अतः इत्थं भूतेन कृतमिति च इत्यनेन उत्तरपदस्य अन्त्यस्य अचः उदात्तता विहिता, ततः अनुदात्तं पदमेकवर्गम् इत्यनेन शेषनिघातः। एवमेव उदाहरणमग्रे अस्ति। प्रमत्तगीतं, प्रमत्तेन गीतम् एवं खलु। अत्रापि नाम इत्थं भूतत्वं वर्तते, नाम प्रमत्तावस्थां आपन्नेन तत्र गीतम् एवं खलु। अतः प्रकृतेपि उत्तरपदान्तोदात्तता भवति। ततः केन भवति, इत्थं भूतेन कृतमिति च इत्यनेन भवति। ततः तत्र अनुदात्तं पदमेकवर्गमिति शेषनिघातः च जायते। ततः प्रमत्तगीतम् इति अस्ति खलु। इदानीम् अग्रे अत्र पङ्क्तिः पठनीया वर्तते। ततः पूर्वं व्याख्याता किं कथयति इति पश्यामः। किं कथयति। कथमेतान्युदाहरणानि यावता कृतमित्युच्यते। तत्र किमुक्तम्, इत्थं भूतेन कृतम् इति कथयति। न च प्रलपितादीनि कृतानि, सुप्तेन प्रलपितं, प्रमत्तेन गीतम् एवं खलु। अत्र कृतानि
इति कोटौ प्रलपितादीनि नान्तर्भवन्ति इति भावः। आदिशब्देन तत्र गीतम् इत्यस्यापि अन्तर्भावः अवगन्तव्यः। कथयति अभूतप्रादुर्भावे एव हि करोतिर्वर्तते। करोति हि यः धातुः कृधातुः यः वर्तते तद् अभूतप्रादुर्भावे भवति। अभूतस्य प्रादुर्भावार्थे करोति हि प्रयुज्यते। घटं करोति, घटः नासीत् अतः तस्य प्रादुर्भावः इदानीं क्रियते इति भावः। कथयति ततश्च सुप्तकृतं सुप्तभावितं उन्मत्तभावितम् इत्यादि क्रमेण एव उदाहर्तव्यम् इत्यतः आहा कृतमितीति मूले उक्तं खलु। किं कृतमिति क्रियासामान्ये करोति हि नाभूतप्रादुर्भावे एव नाम अभूतप्रादुर्भावे एव कृतमिति क्रियासामान्यत्वं यद् वर्तते तद् अभूतप्रादुर्भावे एव भवति इति नास्ति खलु। तद् व्याख्याता किं कृतिसामान्ये करोतिर्वर्तते इति। ततश्च या क्रिया यथा क्रियावचनः धातुः क्रियायां क्रियार्थायाम् इत्यादौ विशेषाणामपि ग्रहणं भवति तद्वदत्रापि। सम्यक्। नाम तत्र यः शब्दः अथवा यः धातुः क्रियासामान्यार्थे प्रयुक्तः भवति तस्मात् क्रियाविशेषस्यापि यथापेक्षं ग्रहणं कर्तुं शक्यते। अतः प्रकृते क्रियासामान्येन क्रियाविशेषाणां प्रलापगीतादीनामपि ग्रहणं भवति। प्रकृते नाम सूत्रे क्रियासामान्यत्वेन कृतम् इति यत् पठितं वर्तते इति भावः। अतः अभूततद्भावे नाम अभूतप्रादुर्भावे एव तत्र कृतमिति क्रियासामान्यत्वं भवति इति नास्ति। एवं खलु। तेन प्रलपिताद्यपि कृतं भवति इत्युच्यते। अतः एतानि उदाहरणानि युज्यन्ते इति भावः। आर्थिकः कश्चन विचारः अस्ति, अवधानेन पठनीयः। अग्रे कथयति ननु सुप्रलपितमित्यादौ कारकादिति योगविभागेनैव सिद्धमित्याशङ्क्याः तृतीयेति मूले उक्तवान् तृतीया कर्मणि इति पूर्वं सूत्रं पठितमस्ति अस्माभिः। इत्यस्यापवादः तेन पूर्वपदप्रकृतिस्वरता विधीयते, सा प्रकृते न भवति इति। अग्रे कथयति तस्य तु योगविभागः न बाधकः। नाम विभागद्वारा एव बाधः न भवति। कुतः तस्य निर्विषयत्वं स्यात् इति। एवं खलु इत्यस्ति। नाम तस्य तृतीया कर्मणि इत्येतस्य निर्विषयत्वं स्यात् तच्च नापेक्षितम्। अतः कस्मिंश्चिदेव स्थरविशेषे तस्य अपवादता अत्र अपेक्षिता। तृतीया कर्मणि इत्येतस्य तु अन्यत्रापि चारितार्थ्यमपेक्षितमेव, चारितार्थ्यमस्ति एव इति भावः। समीचीनम्। अग्रे किं कथयति व्याख्याता अभूतप्रादुर्भाव इति अभूतप्रादुर्भावः निष्पादनम् इति। तद्वस्तुतः पूर्वं वक्तव्यं खलु। तेन प्रलपिताद्यपि कृतं भवति। तत्तु तृतीयेति मूले किमुक्तं तृतीयेति इत्यस्याप्यपवादः इति पूर्वमुक्तवान्। तदनन्तरम् अभूतप्रादुर्भाव इत्येतस्य व्याख्यानं कुर्वन् अस्ति। यद्यपि मूले अभूतप्रादुर्भाव इति चर्चा पूर्वं कृता, तृतीया कर्मणि इत्यस्य अपवादः इति चर्चा पश्चात् कृता वर्तते। अतः मूलग्रन्थपङ्क्तिक्रामभेदः जातः अस्ति व्याख्यायाम्। अत्र भ्रमं न प्राप्नुवन्तु। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रे सूत्रं भवति व्याख्याता इङ्गितं करोति अनो। मूलं पश्यामश्चेत् सूत्रं भवति अनोभावकर्मवचनः इति। तत्र अनः इति प्रथमाविभक्तेः एकवचनान्तं भवति प्रथमं पदम्।
भावकर्मवचनः इत्यपि प्रथमाविभक्तेः एकवचनान्तमेव भवति। भावश्च कर्म च भावकर्मणि तयोः भावकर्म नैव भावश्च कर्मणि भावश्च कर्म च भावकर्मणि तयोः वचनः भावकर्मवचनः इतरेतरयोगद्वन्द्वगर्भ षष्ठीसमासः अत्र भवति। कारकाद्दत्तश्रुतयोरेवाशिषि इत्यतः कारकादित्यनुवर्तते अन्तः इति अधिकारः अत्र सम्बध्यत एव उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते आदिरुदात्तः इत्यतः उदात्तः इति च लभ्यते। सूत्रार्थः द्रष्टव्यः। कारकात् परम् अनप्रत्ययान्तं भाववचनं नाम पूर्वपदमत्र कारकभूतमपेक्षितं ततः उत्तरपदमत्र अनप्रत्ययान्तम् अपेक्षितं। किमुक्तं कारकात् परम् अनप्रत्ययान्तं भाववचनं कर्मवचनं च तद् अनप्रत्ययान्तं भाववचनं स्यात् कर्मवचनं च स्यात्। नाम तत्र अन इति भावे वा कर्मणि वा विहितः स्यात्। अन्तोदात्तं तत्र अन्तोदात्तता भवति इति भावः। व्याख्याता कथयति गतिकारकोपपदात् कृतु इत्यस्य अपवादः पयः पानम् उदाह्रियते। भाववचनोत्तरपदस्य उदाहरणं प्रस्तूयते। ततः कर्मवचनोत्तरपदस्य उदाहरणम् अग्रे द्वितीयम् उदाहरणं तद्रक्ष्यते। सम्यक् व्याख्याता कथयति कर्मणि च येन इति कर्मण्युपपदे भावे ल्युटु कथं कर्मणि च येन संस्पर्शात् कर्तुशरीरसुखं सूत्रं पूर्वं पठितं वर्तते। अतः पयः इति कर्मण्युपपदे पादधातोः भावे प्रकृते ल्युट् प्रत्ययः भवति। अनादेशादिकं यद्भवति तच्च वयं जानीमः एव। अग्रे कथयति व्याख्याता नाम उपपदसमासः प्रकृतेः समासः वर्तते सः उपपदमतिङ् इत्यनेन उपपदसंज्ञां भजते इति भावः। सम्यक् इत्यस्ति। तर्हि प्रकृते तद् गतिकारकोपपदात् कृतिः प्राप्ता भवति व्यवस्था, परन्तु प्रकृतसूत्रेण तस्य बाधः भवति, तस्य अपवादः अयम्। अतः उत्तरपदान्तोदात्तता भवति इति कृत्वा ततः अनुदात्तं पदमेकवर्गमित्यनेन अवशिष्टानां सर्वेषामपि अचां निघातः नाम अनुदात्तता भवति इति भावः। राजभोजनाः शालयः कथयति कृत्युरुडो बहुलम् इति कर्मणि ल्युटु कर्तरि षष्ठीसमासः। सम्यक् कर्मणि अत्र ल्युट् भवति इति भावः। एवं खलु। अतः प्रकृतेपि नाम ल्युटः स्थाने अनादेशः भवति खलु। अतः अनान्तोत्तरपदता प्रकृते अस्ति एव। अतः तत्र गतिकारकोपदात् इति प्रबाध्य अनोभावकर्मवचनः इत्यनेन तत्र उत्तरपदान्तोदात्तस्वरः भवति। ततः अनुदात्तं पदमेकवृजमित्यनेन शेषनिघातश्च जायते। इदानीं दलकृत्यमुच्यते। अनः किं हस्तादायः प्रकृते हस्तेन आदायः इत्यत्र कारकपूर्वपदत्वमस्ति, परन्तु उत्तरपदं यदस्ति तद् अनान्ततान् न भजते। अतः प्रकृते गतिकारकोपदात् कृत्यनेन कृदन्तस्यैव प्रकृतिस्वरः भवति, कृदन्तस्य प्रकृतिस्वरः भवति इति भावः इति अत्र अवगन्तव्यम्। सम्यक्। ततः अन्यत् पृच्छति भेति किं दन्तधावनम् खलु। भेति भावकर्मवचनकथनं कुतः। दन्तधावनं करणे ल्युट् प्रकृते धावनम् इत्यत्र करणे ल्युट् अस्ति। अतः प्रकृते अनोभावकर्मवचनः इत्यनेन सूत्रेण तत्र नाम उत्तरपदान्तोदात्तता न भवति इति भावः। सम्यक्। अतः यथा यथं स्वरान्तरविधानमेव अत्र द्रष्टव्यम्।
कारकात् किं निदर्शनं खलु प्रकृतिदर्शन इति ल्युडन्ततां भजते भाववाचकता वा कर्मवाचकता वा अत्र स्यात् तथापि कारकात् परतः दर्शन इति अनान्तशब्दः नास्ति इति कृत्वा प्रकृते अपि तत्र उत्तरपदान्तोदात्तता न भवति सम्यक् समासस्य इति अन्तोदात्तता अथवा विधानान्तरम् एव अत्र किञ्चन ज्ञेयं समीचीनं ततः अग्रे उच्यते व्याख्याता अस्मिन् सूत्रे तावानेव विशेषः व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति कथयति मन्क्तिन् मूले पश्यामश्चेत् सूत्रं वर्तते मन्क्तिन् व्याख्यानशयनासनस्थानयाजकादिक्रीताः इति इदं सूत्रं भवति सूत्रस्य पदच्छेदः द्रष्टव्यः तत्र मन्क्तिन् व्याख्यानशयनासनस्थानयाजकादिक्रीताः इति प्रथमविभक्तेः बहुवचनान्तं पदं भवति आहत्य एकमेव पदमत्र भवति कथं विग्रहः मञ्च क्तिञ्च व्याख्यानञ्च शयनञ्च आसनञ्च स्थानञ्च याजकादयश्च क्रीतश्च एतेषाम् इतरेतरयोगद्वन्द्वः अत्र भवति ततः याजकादिशब्दः प्रयुक्तः खलु याजकः आदिः येषां ते याजकादयः एवं तत्र विग्रहः ज्ञेयः कारकादतश्रुतयोरेव शिशिः इत्यतः कारकात् इत्यनुवर्तते अन्तः इति अधिकारः तु सम्बध्यते एव ततः उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते आदिरुदात्तः इत्यतः उदात्तः इति च अत्र लभ्यते सम्यक् इति एतावान् विशेषः प्रकृते भवति ततः सूत्रार्थः द्रष्टव्यः मूले पश्यामश्चेत् कारकात् पराणि एतानि कानि मन्क्तिन् व्याख्यानादीनि कारकात् पराणि एतानि उत्तरपदानि अन्तोदात्तानि तत्पुरुषे एवं खलु तत्पुरुषे इति विशेषेण उक्तम् एवं किल इतः पूर्वं तत्पुरुषे इति पदं तु तत्पुरुषे शालायां नपुंसके इत्यत्र दृष्टं खलु अतः ततः अत्र ग्रहणं वा इति चिन्तनीयम् अथवा युक्त्या अयमर्थः क्रियते द्रष्टव्यम् यतः तद्दूरे गतं मण्डूकवृत्त्यैव अत्र आगच्छेत् भवतु नाम कृत्स्वरापवादः इति मूले उक्तं खलु व्याख्याता अपि कथयन्नस्ति क्रीते तु तृतीया कर्मणि इत्यस्य अस्तु तद् नाम क्रीतशब्दे परतः तु तृतीया कर्मणि इति प्राप्तं भवति इति भावः तस्य अपवादः भवति अतः अत्र अधिकस्पष्टतार्थं कृत्स्वरापवादः इत्येतदनन्तरं पूर्णविरामापेक्षया अर्धविरामः यदि स्थाप्येत तर्हि स्पष्टताधिक्यं स्यात् नाम कृत्स्वरापवादः अयं भवति गतिकारकोपदातकृति इत्येतस्य अयम् अपवादः इति भावः क्रीते तु तृतीया कर्मणि इत्यस्यापि अपवादः नाम क्रीतशब्दोऽपि सूत्रे पठितः वर्तते खलु अतः तस्यापि अपवादः अयं भवति इति भावः सम्यक् इति सूत्रार्थः नाम कथं कस्य अपवादः अत्र भवति इत्यपि पठितम् इदम् उदाहरणं पश्यामः कथयति रथवर्त्मेति इत्यस्ति वृतेरधिकरणे मनिन् कर्तरि षष्ठ्याः समासः रथस्य वर्त्म अथवा रथानां वर्त्म इति वा अत्र विग्रहः द्रष्टव्यः इति भावः सम्यक् मनिन् अस्ति इति कृत्वा नित्वात् तत्र आद्युदात्तता प्राप्ता भवति परन्तु प्रकृतसूत्रेण केन मन्क्तिन् व्याख्यानशयनासनस्थानयाजकादिक्रीताः इत्यनेन प्रकृते रथ इति कारकात् परतः विद्यमानस्य मन्नन्तस्य मन् इत्युक्तं खलु मनिन् प्रत्ययः कथं विहितः इति अधुनैव पठितं वा न वा
वृतेरधिकरणे मनिन् इत्युक्तं खलु कर्तृषष्ठ्याः समासः च अतः प्रकृते उत्तरपदान्तोदात्तता एव भवति इति भावः। ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः च जायते। क्तिन् क्तिन्नन्ते परतः पाणिनिकृतिः कथयति कर्मणि क्तिन् नाम कृधातोः क्तिन् प्रत्ययः प्रकृते कर्मणि विहितः वर्तते इति भावः। पूर्वोत्समासः पाणिनेः कृति कर्तृषष्ठ्या समासः पाणिनेः कृति अतः प्रकृते तदेव कृत्स्वरः न भवति परन्तु प्रकृतसूत्रद्वारा उत्तरपदान्तोदात्ततैव भवति इत्यत्र विद्यमानः स्वरः उदात्तः ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः भवति। ततः व्याख्यानशब्दः अस्ति खलु सूत्रे तस्य उदाह्रियते किं छन्दो व्याख्यानमिति करणे ल्युटु। ततः तत्र छन्दसः व्याख्यानं छन्दो व्याख्यानमिति विग्रहे सति कृत्स्वरः प्राप्तः भवति परन्तु प्रकृते प्रकृतसूत्रेण तत्र उत्तरपदान्तोदात्ततैव भवति इति भावः। अतः व्याख्यान नकारात् परतः विद्यमानः अकारः उदात्तः ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः च जायते। सम्यक् अग्रे गच्छति शयनासनस्थानेष्वधिकरणे ल्युटु इति। राजशयनं राज्ञः शयनं राजासनं राज्ञः आसनम् अश्वस्थानम् अश्वस्य स्थानम् अत्र अधिकरणे ल्युटु वर्तते। सम्यक् एते शब्दाः सर्वेपि सूत्रे वर्तन्ते खलु अतः अत्रापि सर्वत्र कृत्स्वरः प्राप्तः परन्तु प्रकृतसूत्रद्वारा उत्तरपदान्तोदात्ततैव भवति। अपि च उत्तरपदान्तोदात्ततायाः परतः प्रकृते तत्र अस्माभिः यथा अनुदात्तं पदमेकवर्जमिति शेषनिघातः अपि अवगन्तव्यः। ततः कथयति ब्राह्मणयाजक इति अग्रिमम् उदाहरणमस्ति खलु याजकशब्दः अपि अस्ति खलु सूत्रे उपान्तिमः शब्दः ब्राह्मणयाजकः कथयति याजकादिभिश्च इति सूत्रे षष्ठीसमासार्थं ये याजकादयस्त एव गृह्यन्ते अतः षष्ठीसमासः भवत्येव इति भावः। अतः प्रकृते तदेव गतिसमासः प्राप्तश्चेत् कृत्स्वरः प्राप्तश्चेत् प्रकृतसूत्रेण उत्तरपदान्तोदात्ततैव भवति। ककारात् परतः अकारः उदात्तः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातश्च भवति इत्यर्थः। तथा गोक्रीतः इत्यस्ति अत्र तदेव उक्तं खलु तृतीया क्रीते तु तृतीयाकर्मणि इत्यस्य नाम तृतीयाकर्मणि इत्यनेन तत्र इत्यस्य प्राप्तिः भवति परन्तु तस्य बाधः भवति इति कृत्वा प्रकृतेपि गोशब्दात् परतः क्रीत इति क्तान्तस्य उत्तरपदभूतस्य उदात्तता भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जम् इति च भवति इति भावः। सम्यक् अग्रे दलकृत्यं चर्च्यते। कारकात् किं व्याख्याता इङ्गितं करोति खलु प्रभूतौ सङ्गतिमिति। इदम् उदाहरणं किञ्चन वर्तते तत्र सङ्गति इत्यत्र वर्तते। प्रकृते कारकात् परत्वं नास्ति क्तिन्नन्तं पदम् अतः प्रकृते उत्तरपदान्तोदात्तता अपि न भवति इति भावः। अग्रे किमुक्तं मूले अत्र तादौ च निति इति स्वरः कः अर्थः सूत्रस्य पूर्वं पठितं सूत्रं तादौ च निति कृत्यतौ तकारादौ निति तुशब्दे वर्जिते कृति परे अनन्तरः गतिः प्रकृत्या गतिसंज्ञकस्य अत्र प्रकृतित्वं भवति कस्य प्रकृते कः सः प्र इत्येतस्य। व्याख्याता किं कथयति तादौ च नीति कृत्यतौ इति पूर्वपदप्रकृतिस्वर एव अत्र भवति। सम्यक् इति अस्ति विशेषः। अग्रिमं सूत्रमादाय वयम् अग्रिमपाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् तत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ती च नैर्गुण्यैर्महर्षिभिर्हृदिमं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। एवञ्च अस्माकं क्रमे समासस्वरप्रकरणस्य अस्य एकविंशः अयं पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।